ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रोत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहृदिवं तोष्टुयमानोऽप्यगुणो विभ्रविजयते तराम् नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र लिङ्गानुशासनम् इत्याख्यं प्रकरणं गतपाठे पठितवन्तः। एतं प्रकरणं सम्पन्नतां च प्रति नीतवन्तः। ततः अस्य प्रकरणस्य अन्तिमः पाठः 10मः पाठः अस्मत्क्रमे प्रवृत्तः। अत्रापि नपुंसकलिङ्गाधिकारः इत्याख्यस्य अवान्तरप्रकरणस्य 4थः पाठः अन्तिमः पाठः प्रवृत्तः। अत्र सर्वादौ सूत्रं पठितं। नवनीतावतानानृतामृतनिमित्तवित्तचित्तपित्तव्रतरजतवृत्तफलितानि इति। एते नवनीतादयः शब्दाः नपुंसकलिङ्गे भवन्ति। ततः सूत्रं पठितं। श्राद्धकुलिशदैवपीठकुण्डभाण्डाङ्काङ्गदधिसख्यस्यास्यास्पदाकाशकण्वबीजानि। श्राद्धादयः एते च शब्दाः तत्र नपुंसकलिङ्गे भवन्ति इति सूत्रस्य अर्थः दृष्टः। ततः अस्माभिः सूत्रं पठितं दैवः पुंसि च। दैव इति यः शब्दः वर्तते सः शब्दः पुल्लिङ्गे अपि भवति इति। दैवं दैवः। ततः धान्याज्यसस्यरूप्यपण्यवर्ण्यधृष्यहव्यकव्य काव्यसत्यापत्यामूल्यशिक्यकुड्यमध्यहर्म्यतूर्यसैन्यानि इति इदं सूत्रं पठितं। धान्यादयः एते शब्दाः नपुंसकलिङ्गे भवन्ति इति सूत्रस्य अर्थः पठितः। तदनन्तरं द्वन्द्ववर्हदुःखबडिशपिच्छबि पिच्छ बिम्ब कुटुम्ब कवच वरशरवृन्दारकाणि इति शब्दः पठितः। एते शब्दाः नपुंसकलिङ्गे भवन्ति इति पठितं। ततः अक्षमिन्द्रिये इति इन्द्रियार्थे गम्यमाने अक्षशब्दः नपुंसकलिङ्गे भवति इति च सूत्रं पठितम्। इन्द्रिये किं रथाङ्गौ मा भूत् इति नपुंसकाधिकारः च अत्र सम्पन्नः। तदनन्तरं स्त्रीपुंसाधिकारः पठितः। अत्र विद्यमानाः शब्दाः स्त्रीलिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति इति एतत् ज्ञापनाय आदौ एव यः अधिकारः आरब्धः स्त्रीपुंसयोः सः पठितः। ततः गोमणियष्टिमुष्टिपाटलिपस्तिशाल्मलित्रुटिमसिमरीचयः इति सूत्रं पठितम्। इयं गौः अयं गौः इति उभयथापि तत्र लिङ्गव्यवस्था भवति। पुल्लिङ्गता अपि भवति स्त्रीलिङ्गता अपि भवति इति पठितं। ततः मृत्युसीधुकर्कन्धुकिष्कुकण्डु रेणवः इति अग्रिमं सूत्रं पठितं। मृत्यु इत्यादयः एते शब्दाः अपि तत्र स्त्रीलिङ्गे पुल्लिङ्गे उभयथापि भवन्ति। तदनन्तरं गुणवचनम् उकारान्तं नपुंसकञ्च इति सूत्रं पठितं। त्रिलिङ्गमित्यर्थः पटु पटुः पट्वी अपत्यार्थस्तद्धिते। अपत्यार्थः तद्धिते भवति सोऽपि स्त्रीलिङ्गे अपि भवति अपि च पुल्लिङ्गे अपि भवति। औपगवः औपगवी इति उभयथापि दृष्टं। ततः इति स्त्रीपुंसाधिकारः पठितः। तदनन्तरं पुन्नपुंसकाधिकारः पठितः। अत्र अधिकारसूत्रं पुन्नपुंसकयोः इति पठितं। ततः घृतभूतमुस्तक्ष्वेलितैरावतपुस्तकैर्मुष्टिकैर्मुष्टिकादिभिः
स्तकबुस्तलोहिताः इति पठितं। घृतादयः इति शब्दाः पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति इति सूत्रस्य अर्थः दृष्टः। अयं घृतः इदं घृतम् इत्यादीनि उदाहरणानि च तत्र दृष्टानि। तदनन्तरं शृङ्गार्घनिदाघोद्यमशल्यदृढाः इति सूत्रं पठितम्। अयं शृङ्गः इदं शृङ्गम् इति उभयथापि तत्र उदाहरणं दृष्टं। तदनन्तरं व्रजकुञ्जकुथकूर्चप्रस्थतर्पार्भार्धर्च दर्भपुच्छाः इति सूत्रं पठितम्। अत्र व्रजादयः यः शब्दाः ते तदेव पुल्लिङ्गे अपि नपुंसकलिङ्गे अपि भवन्ति। सर्वेषामपि शब्दानां तत्र प्रकृतिप्रत्ययविभागः अपि सामान्यतया चर्चितः एव प्राक्तनसूत्रेषु पठितानां शब्दानामपि। ततः कबन्धौषधायुधान्ताः इति अग्रिमं सूत्रं पठितम्। एते शब्दाः अपि कबन्धादयः पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति इति अर्थः स्पष्टः एव। तदनन्तरं दण्डमण्डखण्ड शवसैन्धवपार्श्वाकाशकुशकाशाङ्कुशकुलिशाः एते पुन्नपुंसकयोः स्युः इत्युक्तं। कुशो रामसुते दर्भे योक्त्रे द्वीपे कुशञ्जले इति विश्वः। शलाकावाची तु स्त्रियां। तथा च जानपदकुण्डकोणस्थलिति सूत्रेण अयो विकारे ङीषि कुशी, दारुणि तु टाप्, कुशा वनस्पत्याः स्थतामायात इति श्रुतिः। अतः कृकमिति सूत्रे कुशाकर्णीषु इति प्रयोगश्च। व्याससूत्रे च हानौ तूपायनशब्दे शेषत्वात् कुशाच्छन्दः इति। तत्र शारीरकभाष्येऽप्येवम्। एवञ्च श्रुतिसूत्रभाष्याणाम् एकवाक्यत्वे स्थितः आच्छन्दः इत्यत्र आङ्प्रश्लेषादिपरः भामतीग्रन्थः प्रौढिवादमात्रपर इति विभावनीयं बहुश्रुतैः इति तत्र भामतीग्रन्थस्य तत्र नाम खण्डनम् अत्र विहितं। नाम कुशशब्दः स्त्रीलिङ्गे अपि अस्ति इति, ञन्तोपि अस्ति, आबन्तोपि अस्ति, अर्थभेदेन अस्ति इति। ततः पदाम्बुदककुदाश्च पदाम्बुदककुदाश्च एवं खलु। गृहमेहदेहपट्टपटः अष्टापद अम्बुदककुद एते शब्दाः पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति इति पठितम्। एवञ्च पुन्नपुंसकाधिकारः अत्र सम्पन्नतां गतः। ततः अस्माभिः अवशिष्टलिङ्गाधिकारः पठितः। नाम विशेषेण लिङ्गविशेषः न भवति एतेषां शब्दानाम्, अथवा सर्वेषु अपि शब्देषु लिङ्गसाम्यं भवति इति अविशिष्टलिङ्गम् इति तत्र सूत्रं पठितं। नाम अधिकारसूत्रं पठितं। नाम विशिष्टं किञ्चन लिङ्गम् एतेषां शब्दानां न भवति। तर्हि के ते इति चेत् अग्रिमसूत्रं पठितम्। अव्ययं कति युष्मदस्मदः, अव्ययभूताः शब्दाः, कति शब्दः, युष्मच्छब्दः, अस्मच्छब्दश्च एतेषां लिङ्गविशेषः न भवति। ततः षणान्तासङ्ख्या या भवति सापि अविशिष्टलिङ्गा भवति, सर्वस्मिन्नपि लिङ्गे समाना भवति। 5 6 7 8 9 इत्येव सर्वत्र रूपं समानं भवति इति। शिष्टा पर्वत् अवशिष्टा या सङ्ख्या भवति सा तु विशेष्यवत् भवति इति। एकः पुरुषः, एका स्त्री, एकं कुलम्, अथवा 2 पुरुषौ, 2 स्त्र्यौ एवं खलु। इत्येवं रीत्या तद् एकतः 4 इति संख्यां यावत् परवल्लिङ्गता अत्र नाम विशेषलिङ्गता अत्र अवगन्तव्या भवति। तदनन्तरं सूत्रं पठितं गुणवचनञ्च। गुणवचनमपि परवद् भवति, नाम विशेष्यवत् भवति। शुक्लः पटः, शुक्लापटी, शुक्लं वस्त्रं। ततः कृत्याश्च, कृत्यप्रत्ययान्ताः अपि विशेषानुसारिणः भवन्ति। लेखो लेखनीयः, कथा श्रोतव्या, पुस्तकं पठनीयम् इत्यादयः प्रयोगाः अत्रापि द्रष्टुं शक्याः। ततः करणाधिकरणयोः ल्युट् च इति। करणाधिकरणयोः विहितः यः ल्युट् सोऽपि विशेषनिघ्नः भवति इति। तत्र इद्मप्रवृश्चनः इति
गोदोहनीस्थाली इति च उदाहरणद्वयं दृष्टं। सर्वान्ते सूत्रं पठितं सर्वादीनि सर्वनामानि इति। नाम तत्र सर्वादीनि सर्वनामानि शब्दस्वरूपाणि यानि वर्तन्ते तानि अपि विशेष्यनिघ्नानि भवन्ति। परवत्वं तेषां भवति, नाम विशेष्यानुसारं तेषां लिङ्गं भवति इति च पठितम् इति। तत्र अविशिष्टलिङ्गप्रकरणमपि तत्र सम्पन्नताङ्गतं, लिङ्गानुशासनप्रकरणमपि सम्पन्नताङ्गतम्। अन्तिमः पाठः लिङ्गानुशासनप्रकरणस्य अस्माकं क्रमे तत्र सम्पन्नः, किञ्च दशमः अयं पाठः आसीत्। अपि च अत्र लघु लघु अन्ये पाठाः अपि सर्वेपि, नाम स्त्रीपुंसाधिकारस्य पुंनपुंसकाधिकारस्य अविशिष्टलिङ्गाधिकारस्य एतेषाम् एकः पाठः प्रवृत्तः। नपुंसकलिङ्गाधिकारस्य तु चतुर्थः पाठः च प्रवृत्तः। एते अवान्तरपाठाः प्रवृत्ताः। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। कृत्याश्च कृत्यप्रत्ययान्ताः पर्वतबोध्याः सर्वादीनि सर्वनामानि सर्वनामसंज्ञकानि सर्वादीनि पर्वतबोध्यानि स्पष्टार्थेति लोकव्युत्पत्त्यैव तत्तल्लिङ्गाभिधानसिद्धत्वात् अतएव लिङ्गमशिष्यं लोकाश्रयत्वाल्लिङ्गस्येति भगवता भाष्यकृतोक्तं। तेन यौगिकेषु शब्देषु लोकव्युत्पत्तिरेव लिङ्गाभिधाने प्रमाणमिति सिद्धम् इति लिङ्गानुशासनविवरणम् इति। तत्र एषा व्याख्या, नाम भैरवचन्द्रकलाव्याख्या अपि सम्पन्नतां गता। अधुना वयम् अग्रिमं प्रकरणं पठामः। यद्यपि क्वचित् इदं प्रकरणं यदस्माभिः अधुना पठ्यते, पाणिनीयशिक्षा इति, कौमुद्यां नान्तर्भाव्यते। यतः अस्माभिः ह्यः अपि पठितं खलु, सम्पूर्णाचेयं सिद्धान्तकौमुदी, नाम सिद्धान्तकौमुदी यत्र सम्पन्ना भवति इति, अथवा जाता। तथापि पाणिनीयपञ्चाङ्गं लोके प्रसिद्धं वर्तते। मतभेदाः तत्र वर्तन्ते। लिङ्गानुशासनविषयेपि मतभेदाः भवन्ति। तद् पाणिनीयकृतं नास्ति, केनचन अन्येन रचितं वर्तते। तद्वत् इदानीं पाणिनीयशिक्षा या अस्ति सापि तस्याः शिक्षायाः विषये अपि इत्थं वादाः श्रूयन्ते। तथापि तत्र सिद्धान्तकौमुद्याः अन्ते प्रकाशकैः एषा पाणिनीयशिक्षा योज्यते। श्लोकात्मकरूपेण एषा पाणिनीयशिक्षा प्रसिद्धा वर्तते। अतः अस्याः अपि वयं पाठम् अत्र कुर्मः। नव्यक्रमे तावत् पाणिनीयशिक्षा श्लोकात्मिका स्वीक्रियते। वस्तुतः पाणिनीयशिक्षायाः द्विधा पाठाः उपलभ्यते। सूत्रात्मकः पाठः एकः वर्तते, श्लोकात्मकः पाठः च अपरः वर्तते। तत्र सूत्रात्मकः यः पाठः वर्तते, तस्य पाठस्य सः पाठः पाणिनीकृतः वर्तते इति विद्वत्सु केषुचित् अवधारणा वर्तते। तत्र सूत्रात्मकस्य पाठस्य सर्वप्रथमतया सम्पादनं यदि कृतं तर्हि महर्षि दयानन्दसरस्वती महोदयः आर्यसमाज संस्थायाः संस्थापकः, तेन महोदयेन वर्णोच्चारणशिक्षा इत्याख्यस्य ग्रन्थस्य सम्पादनं तत्र 37उत्तर-1900 विक्रमसंवत्सरे कृतमासीत्। ततः परं तत् परम्परायामेव अग्रे महान् पण्डितः कश्चन प्रवृत्तः, पण्डितयुधिष्ठिरमीमांसकवर्यः, सः तस्य पुनः प्रकाशनं कृतवान्। नाम तत्र अवशिष्टानामपि अंशानां, लुप्तांशानाम् अथवा मात्रिकाभेदं सर्वं दृष्ट्वा तत्र ऊनपञ्चाशतोत्तर-1900 संवत्सरे विक्रमसंवत्सरे सः तस्य पुनः प्रकाशनं कृतवान्। तत्र आहत्य 70 सूत्राणां 70 तत्र वर्तते।
एवमेव तत्र श्लोकात्मिका शिक्षा अपि लभ्यते। अत्र द्विधा पाठः लभ्यते। लघुपाठः एकः भवति, वृद्धपाठः एकः भवति। लघुपाठे तु 35 श्लोकाः वर्तन्ते। वृद्धपाठे अथवा बृहत्पाठे 60 श्लोकाः वर्तन्ते। ते 60 श्लोकाः एव अस्माभिः इतः परमग्रे पठनीयाः वर्तन्ते। तत्र श्लोकपाठः यः वर्तते तत्र काचित् टीका, प्रकाश इत्याख्या टीका अपि लभ्यते। तत्र पाणिनेः अनुजस्य पिङ्गलवर्यस्य एषा कृतिः भवति इति अपि उक्तं वर्तते इत्यपि श्रूयते। परन्तु महर्षि दयानन्दसरस्वती महोदयस्तु तत्र सूत्रात्मिका या शिक्षा वर्तते तां शिक्षामेव तत्र पाणिनीयां मनुते। श्लोकात्मिका शिक्षा पाणिनीय शिक्षा नास्ति, नाम पाणिनिना रचिता शिक्षा नास्ति। तत्र अथ शिक्षां प्रवक्ष्यामि पाणिनीयं मतं यथा इति एवं रीत्या यत्र वचनानि श्रूयन्ते, अथवा येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं पाणिनीं कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इति यदि नाम एतद् अग्रे आगमिष्यति, यदि स्वयं लिखितवान् स्यात् तर्हि स्वस्मै एव नमस्कारः कुतः युज्येत इत्यादिकं सर्वं वर्तते। विद्वत्सु अत्र मतभेदाः सन्ति, परन्तु वयं तावत् नाम यथा नव्यक्रमे कौमुदी ग्रन्थेषु एषा श्लोकात्मिका शिक्षा दृश्यते, तस्याः एते श्लोकाः 60 श्लोकाः ये वर्तन्ते, एतेषां श्लोकानां सामान्येन अर्थकथनमत्र करिष्यामः। यद्यपि महान्तः गभीराः विषयाः अत्र वर्तन्ते, येषाम् इतोपि स्पष्टीकरणं प्रातिशाख्यग्रन्थानां गभीरतया अगाधतया आलोडनम् अध्ययनं विना कदाचित् पूर्णतां स्पष्टतां न गच्छेयुः। यथा यमस्वरूपविषये अथवा प्रकारान्तरेण उदात्तानुदात्तस्वरितविषये अत्र कः अभिप्रायः श्लोकस्थः स्यात् इति महान् विचारः अत्र श्लोकेषु भवितुमर्हति। परन्तु श्रोतॄणां भवतां सामान्यतया कश्चन सरलः बोधः श्लोकानां येषां ज्ञायेत, सामान्यतया वा अभिप्रायः येषां श्लोकानां ज्ञातः स्यात्, तथा रीत्या वयम् एतेषां श्लोकानाम् अर्थज्ञानं कर्तुम् अत्र यत्नं कुर्मः। एवञ्च पाणिनीयशिक्षा इत्याख्यस्य ग्रन्थस्य तत्र अस्माकं क्रमे अधुना प्रथमः पाठः आरब्धः भवति। तत्र प्रथमं श्लोकम् अधुना वयं पठामः। अथ शिक्षां प्रवक्ष्यामि पाणिनीयं मतं यथा शास्त्रानुपूर्व्यं तद्विद्यात् यथोक्तं लोकवेदयोः इति पदच्छेदं पश्यामः। अथ अव्ययं भवति शिक्षां, शिक्षा इत्येतस्य द्वितीया विभक्तेः एकवचनान्तं भवति। प्रवक्ष्यामि इति क्रियापदं भवति। प्रपूर्वकात् वचपरिभाषणिति धातोः लटि उत्तमपुरुषस्य एकवचने भवति। पाणिनीयं मतं यथा, पाणिनीयम् इति प्रथमाविभक्तेः एकवचनान्तं भवति नपुंसकलिङ्गे। मतम् इत्यपि तथैव। यथा इति अव्ययं भवति। शास्त्रानुपूर्व्यम् इति द्वितीया विभक्तेः एकवचनान्तं भवति। तद्विद्यात्, तद् इत्यपि द्वितीया एकवचनान्तं भवति नपुंसकलिङ्गे। विद्यात् इति विधिलिङ्गलकारस्य क्रियापदं भवति विद् धातोः। यथोक्तम् इति अव्ययीभावस्थम् अव्ययं भवितुमर्हति। यदि पृथक्तया स्वीकृतं तर्हि यथा इति पृथक् अव्ययं ग्राह्यम्, उक्तम् इति पृथक् ग्राह्यं। लोकवेदयोः इति तत्र सप्तमी विभक्तेः द्विवचनान्तं पदमिदं गृहीतुं शक्यं। नाम अथ शिक्षां प्रवक्ष्यामि, अधुना अहं तत्र शिक्षायाः प्रवचनं करोमि। तत्र महर्षेः पाणिनेः मतानुसारं शिक्षा
इत्याख्यं यद्वेदाङ्गं वर्तते तस्य अहं प्रवचनं करोमि पाणिनीयं मतं यथा इत्युक्तं खलु न वा। शास्त्रानुपूर्व्यं तद्विद्यात् यथोक्तं लोकवेदयोः एवं खलु। नाम इदं पाणिनीयं मतं यत् वर्तते एवं खलु तत् शास्त्रस्य उपदेष्टारः ये अभूवन् तेषां परम्परातः यत् प्राप्तं वर्तते तादृशम् इदं मतं लोकवेदानुकूलम् अस्माभिः अवगन्तव्यम् इति भावः। शास्त्रस्य आनुपूर्यं भवति खलु किञ्चन प्राक्तनाः आचार्याः भवन्ति ते एवं निर्दिष्टवन्तः भवन्ति तेषां परम्परातः केचन विषयाः लब्धाः भवन्ति एवं खलु। अतः इदं पाणिनीयं मतमपि शास्त्रानुपूर्व्यं वर्तते। अतः तद् यथा उक्तं वर्तते लोकस्य कृते वेदस्य कृते च एवं खलु। तथैव पाणिनेः अपि अत्र यत् मतं वर्तते शिक्षामादाय यत् मतं वर्तते तत्र वेदाङ्गत्वेन शिक्षा इति या वर्तते लोकोपकारिणी वेदोपकारिणी च या वर्तते सा पाणिनीयशिक्षा मया अधुना उच्यते इति अस्य श्लोकस्य अभिप्रायः भवति। एवमेव वयं नाम सामान्यतया अभिप्रायं ज्ञात्वा शब्दानाम् अर्थं ज्ञात्वा उत्तरोत्तरं विषयं समग्रमपि अध्येतुं प्रयतिष्यामहे। इदानीम् अग्रिमं श्लोकं पठामः। अग्रे कथयति प्रसिद्धमपि शब्दार्थं प्रसिद्धमपि शब्दार्थम् अविज्ञातमबुद्धिभिः पुनर्व्यक्तीकरिष्यामि वाच उच्चारणे विधिम् इति अस्ति। प्रसिद्धं द्वितीया विभक्तेः एकवचनान्तं भवति, अपि इति अव्ययं भवति, शब्दार्थम् इत्यपि द्वितीयान्तं भवति, अविज्ञातम् इत्यपि द्वितीयान्तम्, अबुद्धिभिः तृतीया विभक्तेः एकवचनान्तं, पुनः इति अव्ययं, व्यक्तीकरिष्यामि उत्तमपुरुषस्य एकवचने भवति, अव्यक्तं व्यक्तं करिष्यामि इति अभूततद्भावे चिप्रत्ययान्तः गतिसंज्ञकः शब्दः करिष्यामि इति क्रियापदात् पूर्वमत्र वर्तते। एषा व्यवस्था पठिता अस्ति अस्माभिः। वाचः इति वाच इति शब्दस्य षष्ठ्यन्तं भवति, उच्चारणे इति सप्तम्यन्तं भवति, विधिम् इति द्वितीया विभक्तेः एकवचनान्तं भवति इत्यस्ति। किं कथयति प्रसिद्धमपि शब्दार्थं नाम शब्दार्थः यद्यपि प्रसिद्धः वर्तते, यद्यपि विद्वत्सु साधुशब्दोच्चारणस्य विधिः अथवा यद्विधानं वर्तते तत् प्रसिद्धं वर्तते, परन्तु तत् कीदृशं वर्तते अबुद्धिभिः विज्ञातः वर्तते। सः कः प्रसिद्धः शब्दार्थः सः अबुद्धिभिः अविज्ञातः वर्तते। अत्र बुद्धिः नाम अविद्यमाना बुद्धिः अथवा अल्पा बुद्धिः येषां ते। पुनर्व्यक्तीकरिष्यामि एवं खलु। तर्हि अल्पबुद्धयः ये वर्तन्ते तेषां जिज्ञासार्थं पुनः तं शब्दार्थम् अत्र व्यक्तीकरिष्यामि, तस्य अत्र पुनः प्रकटनं करिष्यामि। वाचः उच्चारणे विधिं नाम वर्णोच्चारणविधिः यः वर्तते तं वर्णोच्चारणविधिम् अहं पुनः प्रकृते प्रकटीकरिष्यामि इति भावः। नाम प्रसिद्धं शब्दार्थं पुनः व्यक्तीकरिष्यामि इति भावः। कीदृशं नाम अबुद्धिभिः विज्ञातं प्रसिद्धम् अपि शब्दार्थम् अत्र व्यक्तीकरिष्यामि वाचः उच्चारणे विधिम्। अपि च तद् वाचः उच्चारणे कः विधिः भवति, किं विधानं भवति, एतत् सर्वमपि अहम् अत्र वदिष्यामि इति अस्य श्लोकस्य अभिप्रायः भवति। ततः अधुना अग्रिमश्लोके कति वर्णाः भवन्ति
इत्येतस्मिन् विषये उद्घोषणां करोति ग्रन्थकारः, नाम एतावन्तः वर्णाः अत्र भवन्ति इति। तत्र कथयति त्रिषष्टिश्चतुष्षष्टिः त्रिषष्टिश्चतुष्षष्टिः वावर्णाः शम्भुमते मताः। तथा न वा इत्येतावत्पर्यन्तः एकः पादः, एवं खलु। त्रिषष्टिश्चतुष्षष्टिर्वा त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः प्राकृते संस्कृते चापि स्वयं प्रोक्ताः स्वयंभुवा इति श्लोकः। तत्र त्रिषष्टिः इति स्त्रीलिङ्गे तत्र प्रथमाविभक्तेः नित्य एकवचनान्ते पदं भवति। संख्यावाचकः खलु। तत्र विंशत्याद्याः सदैकत्वे खलु तासु चानवते स्त्रियः इति पठितमस्ति अस्माभिः। लिङ्गानुशासनेपि एषा चर्चा आगता। चतुष्षष्टिः इत्यपि तथैव पदं वर्तते स्त्रीलिङ्गे प्रथमाविभक्तेः एकवचने। वा इति अव्ययं, वर्णाः इति प्रथमा बहुवचनान्तं पुल्लिङ्गे, शम्भुमते शम्भोः मतं शम्भुमतं तस्मिन् शम्भुमते मताः इति वर्णाः इत्यस्य विशेषणं भवति। प्राकृते संस्कृते चापि, प्राकृते इति सप्तम्यन्तं, संस्कृते सप्तम्यन्तं, च अव्ययम् अपि अव्ययं, स्वयं प्रोक्ताः, स्वयम् इति अव्ययं भवति, प्रोक्ताः इति तत्र वर्णाः इत्यस्य एव विशेषणं भवति। स्वयंभुवा, स्वयंभू इति शब्दस्य तृतीयाविभक्तेः एकवचनान्तम् इदं भवति। एवं खलु शम्भुः शिवः, स्वयंभूः ब्रह्मा। सम्यक्। तर्हि अन्वये क्लेशः नास्ति अत्रापि वर्णेषु, नाम सरलः श्लोकः वर्तते। नाम त्रिषष्टिः चतुष्षष्टिः वा, नाम त्रिषष्टिसङ्ख्याकाः चतुष्षष्टिसङ्ख्याकाः वा वर्णाः शम्भुमते मताः। सम्यक्। नाम महेश्वरः यः वर्तते तन्मते मताः वर्तन्ते। महेश्वरः नाम शिवः, कैलासक्षेत्रस्य राजा, महान् विद्वान्, वैयाकरणः, वेदाङ्गानां ज्ञाता, प्रसिद्धः योगी च अयं भवति। शैवव्याकरणप्रवर्तकः अथवा शैवव्याकरणस्य मूलभूतः अयं भवति इति अस्ति किञ्चन व्याकरणे ऐतिह्यम्। तर्हि शम्भुमते मताः प्राकृते संस्कृते चापि स्वयं प्रोक्ताः स्वयंभुवाः। नाम एते एव त्रिषष्टिः अथवा चतुष्षष्टिः वर्णाः ये वर्तन्ते, एवं खलु, ते स्वयं स्वयंभुवा, नाम ब्रह्मणा स्वयं प्राकृते संस्कृते अपि प्रोक्ताः वर्तन्ते। प्राकृते संस्कृते चापि, नाम प्राकृतभाषा या वर्तते। अत्र एकः विषयः, नाम संस्कृतं, नाम प्राकृतभाषा काचित् भवति खलु। प्राकृतशब्दस्य विविधाः अर्थाः स्वीक्रियन्ते। प्रकृतिभूतम् अथवा प्रकृत्या प्राप्तं यत् संस्कृतभाषा भवति। केचन प्राकृतभाषा नाम संस्कृतभाषातः किञ्चित् भिन्ना भवति, लोके प्रयुज्यते इत्यपि मन्वते। पुनः संस्कृतभाषायामपि द्वैविध्यं तु वयं जानीमः। नाम लोकसंस्कृतमेकं भवति, वैदिकसंस्कृतमेकं भवति। तर्हि उभयथापि तत्र अर्थस्वीकारे तत्र प्रकृतिश्लोकस्य समन्वयनम् अस्माभिः कर्तुं शक्यते। नाम तदेव प्राकृतसंस्कृतभाषायां प्राकृते संस्कृते चापि, नाम प्राकृतभाषायां संस्कृतभाषायां वा तत्र ब्रह्मणा साक्षात् एते वर्णाः त्रिषष्टिः वा चतुष्षष्टिः वा उक्ताः वर्तन्ते, ये महेश्वरस्य शम्भोः अभिमताः वर्तन्ते। इतः अधिकाः वर्णाः न सन्ति इति भावः।
इति एतेन श्लोकेन उच्यते। अग्रे वक्ष्यते, अग्रे नाम परिगणना करिष्यते, कथम् एते वर्णाः त्रिषष्टिसङ्ख्याकाः चतुष्षष्टिसङ्ख्याकाः वा भवन्ति इत्येतस्मिन् विषये अग्रिमश्लोकद्वयेन गणना करिष्यते। अतः अग्रिमश्लोकद्वयं पठामः, ततः युगपत् श्लोकद्वयस्यापि अर्थचिन्तनं तत्र वयं करिष्यामः। स्वराविंशतिरेकश्च स्पर्शानां पञ्चविंशतिः यादयश्च स्मृता ह्यष्टौ चत्वारश्च यमाः स्मृताः अनुस्वारो विसर्गश्च अह्कः पौचापि पराश्रितौ दुःस्पृष्टश्चेति विज्ञेयो लुकारः प्लुत एव च। स्वराः विंशतिः एकश्च, पश्यन्तु, विंशतिः स्वराः वर्तन्ते, एकश्च नाम एकविंशतिः स्वराः आहत्य वर्तन्ते इति भावः। अ इ उ ऋ एते ह्रस्वस्वराः वर्तन्ते, एतेषामेव दीर्घभेदः अपि वर्तते, प्लुतभेदः अपि वर्तते। लृ वर्णः यः वर्तते सः तत्र ह्रस्वरूपः, अतः आहत्य प्रकृते एते त्रयोदश जाताः यदि, तदनन्तरम् ए ओ ऐ अपि च औ एतेषामपि दीर्घप्लुत स्वरूपभेदसङ्कलनया अष्टौ एते भवन्ति। सम्यक्। एवञ्च त्रयोदश धनम् अष्टौ एकविंशतिः भवन्ति। एवं रीत्या अत्र ह्रस्वदीर्घप्लुतादिभेदेन एकविंशतिः स्वराः एते अवगन्तव्याः। अग्रे किं कथयति? स्पर्शानां पञ्चविंशतिः, कादयो मावसानाः स्पर्शाः इत्युक्तं खलु। नाम पञ्चसु वर्गेषु पञ्चवर्णाः भवन्ति, एते एकविंशतयः भवन्ति। सम्यक्। भवन्तः स्पष्टप्रतिपत्त्यर्थम् एकत्र लिखन्तः गच्छन्ति यदि विषयः स्पष्टः भवति। यादयश्च स्मृताः अष्टौ, य व र ल श ष स ह एते अष्टौ वर्तन्ते। चत्वारश्च यमाः स्मृताः, एवं खलु। तत्र यमस्वरूपः अस्माभिः कौमुद्यां यमस्वरूपं कौमुद्यां वयं पठितवन्तः तत्र, एवं खलु। कुं चुं टुं तुं पुम् इत्यपि केचन वदन्ति। अस्मिन् विषये एव महान् विषयः वर्तते, प्रातिशाख्यपि ज्ञातव्यः यः वर्तते। चत्वारश्च यमाः, ततः किमुक्तम्? अनुस्वारो विसर्गश्च, एकः अनुस्वारः वर्तते, एकः विसर्गः वर्तते, एवं खलु। अह्कः पौ चापि पराश्रितौ, तर्हि अह्क इति अर्थात् जिह्वामूलीयः एकः वर्तते, अफ्प अर्थात् उपध्मानीयः एकः वर्तते, चापि पराश्रितौ नाम एतौ अपि अत्र आश्रितौ वर्तते। दुःस्पृष्टश्चेति विज्ञेयौ, विज्ञेयौ इति न, दुःस्पृष्टश्चेति विज्ञेयः। लुकारः प्लुत एव च, नाम अयं लुकारः कैश्चित् दुःस्पृष्टः मन्यते, कैश्चित् प्लुतः मन्यते, एवम् अत्र मतभेदः अस्ति। तथा दुःस्पृष्टवर्णः नाम प्रकृते द्वयोः स्वरयोः मध्ये आगच्छति यः डकारः अथवा ढकारः, तस्य स्थाने श्रूयते यः ळकारः, ळ अथवा ळः इति, ळकारः इति, सः दुःस्पृष्टवर्णः भवति। सम्यक्। लु तु भिन्नः विषयः, एवं खलु। अतः प्रकृते अपि च किमुक्तम्? अह्कः पौ च पराश्रितौ, नाम परतः कवर्गः अपेक्षितः, पकारः च अपेक्षितः, तदाश्रित्य पवर्गो वा कवर्गो वा वर्णः परतः अपेक्षितः, तदाश्रित्य जिह्वामूलीयवर्णः उपध्मानीयवर्णो वा प्रवर्तते। दुःस्पृष्ट इत्यनेन तदेव ळ इति वर्णः यः भवति, तस्य विषये अपि कौमुद्यां तत्र चर्चा अस्माभिः कृता सामान्येन इति। लुकारः प्लुत एव च, अपि च लुकारः प्लुतः एव भवति
सोऽपि अत्र गृह्यते। एवम् आहत्य अत्र 63 वर्णाः एते भवन्ति इति एतत् श्लोकद्वयेन संस्कृतवाङ्मये अथवा संस्कृतभाषायाम् एतावन्तः वर्णाः भवन्ति इति विवेचनम् अत्र कृतं वर्तते। यमस्वरूपविषये सामान्येन कौमुद्यां पठितं वर्तते, विशेषेण तस्य विवेचनाय प्रातिशाख्यग्रन्थाः अपि द्रष्टव्याः भवन्ति। इदानीम् अग्रिमश्लोके उच्चारणप्रक्रिया कथं सम्पद्यते, तत्र कथं शरीरे प्रक्रिया सम्पन्ना भवति इत्येतस्मिन् विषये अग्रे उच्यते। श्लोकः भवति एवम्: आत्मा बुद्ध्या समेत्यर्थान् मनो युङ्क्ते विवक्षया मनः कायाग्निमाहन्ति सप्रेरयति मारुतम् इति। अत्र आत्मा इति प्रथमाविभक्तेः एकवचनान्तं भवति, पुल्लिङ्गे भवति। आत्मन् इति शब्दः अत्र मूलतः भवति। बुद्ध्या, बुद्धिशब्दस्य तृतीयान्तं समेत्य ल्यबन्तम् अव्ययं भवति। समुपसर्गपूर्वात् इण् धातोः त्वा तस्य स्थाने ल्यप् भवति। अर्थान् द्वितीया बहुवचनान्तं मनः, तत्र द्वितीयाविभक्तेः एकवचनान्तं नपुंसकलिङ्गे मनस् इति शब्दः भवति। युङ्क्ते इति क्रियापदं भवति। प्रथमाविभक्तेः एकवचनान्तं युज् धातोः विवक्षया, विवक्षाशब्दस्य तृतीया एकवचनान्तं भवति। मनः कायाग्निमाहन्ति, मनः इति यत्र प्रथमान्ततां भजते। कायाग्निम् इति द्वितीयाविभक्तेः एकवचनान्तं कायस्य अग्निः कायाग्निः। आहन्ति इति क्रियापदं भवति। आङ्पूर्वकात् हन् धातोः लटि एकवचने। सः तच्छब्दस्य प्रथमाविभक्तेः एकवचनान्तं भवति। प्रेरयति इति णिजन्तं क्रियापदं लटि प्रथमाविभक्तेः एकवचनान्तं भवति। मारुतम् इति द्वितीयाविभक्तेः एकवचनान्तं भवति। एवं खलु? तर्हि अत्र आत्मा बुद्ध्या, नाम आत्मा यः वर्तते अस्मत्सु उपविष्टः चेतनतत्त्वविशेषः, सः बुद्ध्या नाम बुद्धिद्वारा, बुद्ध्याः माध्यमेन अर्थान् समेत्य, नाम अर्थाः ये वर्तन्ते, विषयाः ये वर्तन्ते, तान् सम्यक् प्रकारेण ज्ञात्वा अवगत्य अवधार्य विवक्षया मनः युङ्क्ते। अहम् अन्वयपूर्वकम् अत्र कथयन्नस्मि। नाम वक्तुं यदा इच्छा भवति, किमपि यदा वक्तव्यं भवति, एवं खलु, तदा मनः नियुङ्क्ते, नाम मनसः नियोजनं करोति। नाम किमपि वक्तव्यम् अस्ति, भोः मनः इदानीं त्वया सिद्धेन भाव्यम्, एवं खलु। मनः ततः किं करोति? मनः कायाग्निमाहन्ति इति। तर्हि तादृशं मनः, यत् मनः आत्मना आदिष्टं वर्तते, कायाग्निः नाम शरीरस्य अग्निः यः वर्तते, येन अग्निना, नाम वस्तुतः कायाग्निः नाम जठराग्निविशेषः अत्र विवक्षितः। तादृशः जठराग्निः येन अग्निना शरीरस्य सर्वापि गतिः प्रचलति, यद्विना शरीरं गतिमत् न भवति। एवं खलु? कायाग्निम् आहन्ति, नाम कायाग्निम् आहतं करोति। नाम त्वया इदानीं कार्यं कर्तव्यं वर्तते, अग्रे गन्तव्यं वर्तते, अग्रिमं कार्याय त्वया तत्र सिद्धेन भाव्यम्, अथवा कायाग्निं तत्र प्रेरयति, तत् आहन्ति नाम तस्य उपरि आघातं करोति। आघातः नाम कीदृशः? तं तत्र नियोजितं करोति, नियुक्तं करोति। कः? मनः। कम्? अग्निम्, एवं खलु? सः प्रेरयति मारुतम्, एवं खलु? अपि च सः कः? सः कायाग्निः, अन्तः जठराग्निः यः वर्तते, सः मारुतं नाम वायुं प्रेरयति, येन वायुना तत्र उच्चारणप्रक्रिया सम्पन्ना भवति। एवं खलु? सः नाम ततः परतः सः वायुः कथम् अग्रिमां प्रक्रियाम् अत्र सम्पादयति इति अग्रिमश्लोकद्वारा ज्ञातं भविष्यति।
सम्यक् इति अभिप्रायः अस्य श्लोकस्य वर्तते। अग्रे श्लोकः वर्तते। मारुतस्तूरसी चरन् मन्द्रं जनयति स्वरं प्रातः सवनयोगन्तं छन्दो गायत्रमाश्रितम् इति श्लोकः अग्रिमः। श्लोके आदौ पदच्छेदं पश्यामः। मारुतः इति प्रथमान्तं पदं भवति, तु इति अव्ययपदं भवति, उरसि इति सप्तमीविभक्तेः एकवचनान्तं पदं भवति, उर्स् इति शब्दस्य चरन् इति तत्र चर धातोः शत्रन्तः अयं प्रयोगः भवति। मन्द्रम् इति द्वितीया विभक्तेः एकवचनान्तं भवति, स्वरम् इत्येतस्य विशेषणं भवति। एतत् जनयति इति क्रियापदं भवति, स्वरम् इति द्वितीया विभक्तेः एकवचनान्तं भवति। प्रातः सवनयोगम् इति द्वितीया विभक्तेः एकवचनान्तं तम् इत्यपि तथैव तच्छब्दस्य रूपं भवति द्वितीयान्तं। छन्दः इत्यपि द्वितीयान्तं भवति। गायत्रमाश्रितम् इत्यपि द्वितीयान्तं पदं भवति। गायत्रम् इति पदं भिन्नम्, आश्रितम् इति च भिन्नं पदं भवति। मारुतः तु उर्सि चरन्, नाम मारुतः नाम वायुः यः वर्तते, यः जठराग्निना प्रेरितः भवति, नाम हृदयप्रदेशे सञ्चरणं कुर्वन् अथवा सञ्चरणं करोति सः। मन्द्रं जनयति स्वरं, मन्द्रम् अर्थात् गभीरं स्वरं जनयति, ध्वनिं, स्वरः नाम तद् ध्वनिविशेषः, तं ध्वनिम् उत्पन्नं करोति। प्रातः सवनयोगं तं छन्दः गायत्रमाश्रितं, नाम प्रातः सवनयोगं स्वरं तं, नाम कीदृशं प्रातः सवनयोगं तं स्वरं जनयति, एवं खलु। तर्हि प्रातः सवनयोगं नाम सवनयोगः, सवन इति शब्दः यज्ञस्नानार्थे प्रयुज्यते। तत्र कोशेषु यदि पश्यामः वयं यज्ञविषयकस्नानविशेषः अथवा यागकर्मविशेषः, एवं खलु। तादृशं प्रातः सवनयोगं, प्रातः सवनेन योगः यस्य, तादृशः सः प्रातः सवनयोगः स्वरः यः भवति तं जनयति। पुनः तत्र छन्दो गायत्रमाश्रितम् इत्यस्य अभिप्रायः नाम यः स्वरः अधुना प्रातः सवनयोगः जनितः अथवा जन्यते, सः अयं सः एव स्वरः यः गायत्री छन्दोबद्धमन्त्रेषु, गायत्री छन्दोबद्धमन्त्राणां प्रातः सवनकर्मणि प्रयोगः भवति, अथवा प्रातः सवनकर्मणि तस्य पाठः विहितः भवति वेदे, वेदमन्त्राणाम् उच्चारणसन्दर्भे इति। अत्र अभिप्रायपरतया इदमपि अवगन्तुं शक्यते, नाम गायत्री छन्दः यत् वर्तते तेन छन्दसा विशेषरूपेण सम्बद्धः अयं स्वरः भवति इति। तादृशः एव स्वरः सर्वेषु अन्तः उत्पाद्यते अग्निना, मारुतेन, यः मारुतः, यः वायुः अग्निना प्रेरितः भवति। सः अग्निः केन प्रेरितः भवति? मनसा प्रेरितः भवति। तत् मनः केन प्रेरितं भवति? आत्मना प्रेरितं भवति, एवं खलु। एवं परस्परं वाचः उत्पत्तेः कश्चन क्रमः विशिष्टः अत्र उक्तः वर्तते। समीचीनम्। कण्ठे माध्यन्दिनयुगं मध्यमं त्रैष्टुभानुगं तारं तार्तीयसवनं शीर्षण्यं जगतानुगम् इति। तत्र यः स्वरः पूर्वमुक्तः खलु, नाम मारुतद्वारा स्वरः उत्पाद्यते। मारुतस्तूरसी चरन्मन्द्रं जनयति स्वरं। तत्र कीदृशं स्वरं जनयति सः वायुः इति, नाम तस्य काः अवस्थाः भवन्ति, कथं को गत्वा परिभ्रमणं कृत्वा सः वायुः कीदृशं स्वरविशेषं जनयति इति अत्र उच्यमानं वर्तते। कण्ठे
माध्यन्दिनयुगं मध्यमं त्रैष्टुभानुगम् अर्थात् सः एव मारुतः अर्थात् सः एव वायुः कण्ठे अर्थात् कण्ठस्थाने परिभ्रमणं कुर्वन् तत्र मध्यमस्वरम् उत्पादयति। माध्यन्दिनयुगम् अत्र एवमर्थः द्रष्टव्यः। मध्यमस्वरम् उत्पादयति नाम न तु सः स्वरः मन्द्रस्वरः भवति न च तारस्वरः भवति अर्थात् ध्वनिविशेषः सः मन्द्रोऽपि न भवति तारोऽपि न भवति उच्चैः अपि न भवति मन्दमपि न भवति। एवं खलु। अपि च यस्मिन् स्वरे माध्यन्दिनम् इत्याख्ये सवनकर्मणि त्रिष्टुप् इत्याख्ये छन्दसि छन्दोबद्धाः नाम त्रिष्टुप् इति छन्दसि उपनिबद्धाः ये मन्त्राः भवन्ति तेषाम् उच्चारणं विहितं भवति। तादृशस्य तत्र स्वरविशेषस्य उत्पादनं सः वायुः करोति। ततः उच्यते तारं तार्तीयसवनम् एवं खलु। नाम शीर्षण्यम् इत्यपि तत्र उच्यते नाम शिरः प्रदेशं प्राप्य तत्र परिभ्रमणं कुर्वन् अयं वायुः तारस्वरस्य उत्पत्तिं करोति। तारं तार्तीयसवनं शीर्षण्यं शिरोभागं प्राप्य एवं खलु। तस्मिन् सः अयं तादृशः स्वरः यस्मिन् स्वरे उक्तं खलु मूले जागतानुगं नाम तस्मिन् स्वरे जगति छन्दोबद्धाः मन्त्राः उपनिबद्धाः भवन्ति येषाञ्च सायं सवनकर्मणि तत्कर्म वेदसम्बद्धं कर्म भवति तस्मिन् कर्मणि तस्य पाठः विधीयते। अतः नाम अत्र तात्पर्यमिदं सः वायुः नाम एवं रीत्या स्वरान् तत्र उत्पादयति मन्द्ररूपेण ताररूपेण तेषां तत्र भिन्नभिन्नसवनेषु नाम सवन कर्मणि यागकर्मणि भिन्नभिन्न प्रातः वा सायं वा तस्य स्वरस्य विशेषतया प्रयोगः भवति इति साररूपेण अथवा संक्षेपेण अस्य श्लोकस्य अर्थः अत्र अस्माभिः उक्तः। इदानीम् अग्रिमश्लोकद्वयेन अस्माभिः द्रष्टव्यं वर्तते। नाम सः प्राणवायुः कथं तत्र वर्णानाम् उत्पत्तिं करोति तेषां वर्णानां च कतिधा विभागः क्रियते इति। तदर्थं श्लोकद्वयं पठामः अग्रे 9मं 10मं च। तत्र उच्यते सोदीर्णो मूर्ध्न्यभिहतो वक्त्रमापद्यमारुतः वर्णान् जनयते तेषां विभागः पञ्चधा स्मृतः स्वरतः कालतः स्थानात् प्रयत्नानुप्रदानतः इति वर्णविदः प्राहुः निपुणं तन्निबोधत इति। सः उदीर्णः मूर्धन्यभिहतः सः कः सः वायुः मारुतः एवं खलु। उदीर्णः नाम ऊर्ध्वं प्रति सः यदा गतः भवति मूर्धन्यभिहतः मूर्धनि अभिहतः नाम मूर्धनि तत्र अस्माकं शिरसः अधोभागविशेषः यः अन्तः भवति तत्र तस्य अभिहननम् अर्थात् स्पर्शविशेषः जायते। तत्र स्पर्शं सम्प्राप्य अभिहननं सम्प्राप्य पुनः पश्यन्तु वक्त्रमापद्य मारुतः सः मारुतः अत्रैव अस्ति खलु नाम पुनः तद् मुखं प्रति आगच्छति एवं खलु। मुखे के भवन्ति ताल्वादीनि स्थानानि भवन्ति एवं खलु तत्र आगच्छति सम्यक्। वर्णान् जनयते तेषां विभागः पञ्चदः स्मृतः अपि च तत्र आगत्य अकारादीनां वर्णानाम् उत्पत्तिं करोति सम्यक्। अपि च येषाम् एव वर्णानां तत्र पञ्चधा विभागः स्मृतः वर्तते इति भावः। कथं पञ्चधा तत्र कालः विभागः क्रियते इति चेत् स्वरतः कालतः स्थानात् स्वरतः इत्येकं कालतः इति द्वितीयं स्थानात् इति तृतीयं प्रयत्नानुप्रदानतः
एवं खलु स्पृष्टादयः ये प्रयत्नाः भवन्ति इति चतुर्थः विषयः, अनुप्रदानतः इति च पञ्चमः विषयः इति वर्तते। आं, तर्हि स्वरतः कोऽर्थः नाम तत्र उदात्तादयः स्वराः भवन्ति खलु, उदात्तः अनुदात्तः स्वरितः एतादृशाः स्वराः तत्र उत्पद्यन्ते। पुनः कालः, तेषां वर्णानां कालः अपि भवति, ह्रस्वः दीर्घः प्लुतः इत्येवं रीत्या ते कालाः अस्माभिः पूर्वं पठिताः वर्तन्ते। ततः किमुक्तं स्थानात् इति, तत्र ताल्वादीनि स्थानानि खलु भवन्ति अन्तः, कण्ठताल्वादीनि, ते वर्णाः तेषां नाम कश्चन स्थानविशेषः भवति। अपि च प्रयत्नानुप्रदानतः प्रयत्नकारणाच्च, एवं खलु, तत्र स्पृष्टेत्यादयः प्रयत्नाः अस्माभिः पठिताः। अनुप्रदानतः नाम तत्र विवारादयः बाह्यप्रयत्नाः ये वर्तन्ते ते, प्रयत्न इत्यनेन आभ्यन्तरप्रयत्नाः अवगन्तव्याः, अनुप्रदान इत्यनेन बाह्यप्रयत्नाः अवगन्तव्याः। एवं रीत्या पञ्चदः विभागः तेषां वर्णानां भवति इति। सम्यक्। इति वर्णविदः प्राहुः निपुणं तन्निबोधत इति। नाम एवं रीत्या वर्णविदः वर्णान् विदन्ति, वर्णानां ज्ञानं येषां वर्तते ते जनाः इत्थं प्राहुः, इत्थं कथयन्ति। निपुणं तन्निबोधत, निपुणं नाम विषयविशेषम् एतं तन्निबोधत, नाम तस्य भवन्तः ज्ञानं कुर्वन्तु अथवा यूयं ज्ञानं कुरुता इति भावः। नाम स्पष्टतया अस्य विषयस्य अवगमनं कुर्वन्तु, कथं वर्णोत्पत्तिप्रकारः वर्तते इति। तर्हि पश्यन्तु कथम् आत्मनः आरभ्य प्रक्रिया अस्ति वर्णोत्पत्तेः। आत्मा कथं मनः प्रेरयति इति अस्माभिः दृष्टं। मनः उदराग्निं प्रेरयति, उदराग्निः तत्र मारुतं प्रेरयति, मारुतः तत्र स्वरं जनयति इति अत्र श्लोकद्वयस्य अभिप्रायः भवति। इदानीम् अग्रिमश्लोकमाध्यमेन तत्र के स्वराणां कति भेदाः भवन्ति, अपि च कालस्य च के भेदाः भवन्ति इति अग्रे पठ्यमानं वर्तते। श्लोकः वर्तते, 11 श्लोकः भवति अग्रिमः। उदात्तश्चानुदात्तश्च स्वरितश्च स्वरास्त्रयः ह्रस्वो दीर्घः प्लुत इति कालतो नियमा अचि। अचि इति अन्तिमं पदं वर्तते खलु। अचि नाम स्वरः, तत्र स्वरवर्णाः विवक्षिताः वर्तन्ते। तर्हि अजुवर्णेषु नाम स्वरेषु तत्र उदात्तश्चानुदात्तश्च स्वरितश्च स्वरास्त्रयः, नाम एते त्रयः स्वराः भवन्ति। एकः उदात्तः, अपरः अनुदात्तः, अपरश्च स्वरितः। सम्यक्। ह्रस्वो दीर्घः प्लुतः इति कालतः नियमाः। अपि च ह्रस्वः दीर्घः नाम स एव अच् यः वर्तते अथवा स एव स्वरः ह्रस्वभेदेन, ह्रस्वः अर्थात् एकमात्राकालिकत्वं भजते, दीर्घः मात्रा द्वयात्मकः भवति, प्लुतः मात्रा त्रयात्मकः भवति अथवा त्रिमात्राकालिकः प्लुतः भवति इति भावः। इति अस्य श्लोकस्य अभिप्रायः भवति। इदानीम् अग्रिमे श्लोके तत्र गायनादौ प्रयुज्यन्ते खलु सप्तस्वराः, तेषां विषये उच्यते। किम् उच्यते? उदात्ते निषादगान्धारौ अनुदात्तऋषभधैवतौ स्वरितप्रभवा ह्येते षड्जमध्यमपञ्चमाः। सम्यक्। तत्र सप्तस्वराः ये भवन्ति, तेषु सप्तसु स्वरेषु निषादः, उदात्ते पश्यन्तु पङ्क्तिं पश्यन्तु, उदात्ते निषादगान्धारौ अर्थात् निषादः अपि च गान्धारः, इत्येतत् स्वरद्वयम् उदात्तत्वेन परिगण्यते। सम्यक्। एवमेव अनुदात्ते ऋषभधैवतौ इत्युक्तं खलु, अर्थात् ऋषभः धैवतः, एतत् स्वरद्वयम् अनुदात्तं भवति। सम्यक्। स्वरितप्रभवा ह्येते, एते स्वरितप्रभवाः वर्तन्ते, नाम
स्वरितात् प्रभवः उत्पत्तिः एतेषां भवति। के? षड्ज मध्यमपञ्चमाः। षड्जः अर्थात् सा, मध्यमः अर्थात् मा, पञ्चमः अर्थात् पा, सारेगामपा इति उच्यते खलु, एवं खलु। एते त्रयः स्वरितमूलकाः शब्दाः भवन्ति इति उदात्तानुदात्तस्वरितानां तत्र निषादगान्धारादिभिः निषादगान्धारादयः ये सन्ति तेषां कथं विभागः उदात्तादिस्वरैः भवति, त्रिभिः स्वरैः भवति। कः तत्र निषादादिः स्वरः प्रकृते कस्मिन् कोटौ, नाम कः उदात्ते तिष्ठति, कः अनुदात्ते तिष्ठति, कः अनुदात्ते वा अन्तर्भवति इति प्रकृते इदम् उक्तं वर्तते एतेन श्लोकेन। इदानीम् अग्रे उच्चारणस्थानानां विषये वक्तुम् आरब्धवान् अस्ति श्लोककारः। कथयति, अष्टौ स्थानानि वर्णानाम् उरः कण्ठः शिरस्तथा जिह्वा मूलञ्च दन्ताश्च नासिकोष्ठौ च तालु च इत्युच्यते। वर्णानाम् अष्टौ स्थानानि वर्तन्ते। कानि तानि इति चेत् श्लोके एव पश्यन्तु। उरः, कण्ठः, शिरः, जिह्वामूलं, दन्ताः, नासिका, ओष्ठौ, तालु च इत्युच्यते। एवं खलु। एतानि अष्टौ स्थानानि वर्णस्य उत्पत्तेः अत्र शिक्षायाम् उक्तानि वर्तन्ते। एतावानेव विशेषः अस्मिन् सूत्रे वर्तते, अस्मिन् श्लोके वर्तते। सम्यक्। इदानीम् अग्रिमश्लोकमाध्यमेन शिक्षाकारः विसर्गस्य कति गतयः भवन्ति, विसर्गः केन केन रूपेण श्रूयते इत्येतं विषयं कथयति। 14 श्लोकः भवति। श्लोकः इत्थं भवति, ओभावश्च विवृत्तिश्च शशसा रेफ एव च जिह्वामूलमुपध्मा च गतिरष्टविधोष्मणः। एवं प्रकृते उष्मन् शब्दः यः प्रयुक्तः वर्तते सः विसर्गस्य कृते उक्तः वर्तते। एवं खलु। नाम ओभावश्च, नाम अस्य उष्मणः, नाम अस्य विसर्गस्य ओभावश्च, नाम क्वचित् ओकारः भवति, दृष्टं खलु। रू भवति, तस्य रेफः भवति, तस्य रोः उत्वं भवति, गुणः भवति, ओ इति लभ्यते। एवं खलु। विवृत्तिश्च, विवृत्तिः इत्यनेन रिक्तता, लोपः इति अर्थः प्रकृते विवक्षितः वर्तते। शशसाः इत्युक्तं खलु। क्वचित् शकारः भवति, रामश्येत् इत्यादिषु दृष्टं खलु। शकारः क्वचित् शकाररूपेण श्रूयते, क्वचित् सकारः सकाररूपेण श्रूयते। ते सर्वेपि प्रयोगाः अस्माभिः पूर्वं पठिताः वर्तन्ते। रेफ एव च, क्वचित् रेफरूपेण श्रूयते। जिह्वामूलमुपध्मा च, उपध्मन् इति शब्दात् तत्र उपध्मानीयः विवक्षितः वर्तते। क्वचित् जिह्वामूलीयत्वेन श्रूयते, क्वचित् उपध्मानीयत्वेन अयं विसर्गः श्रूयते। एवं खलु। गतिरष्टविधोष्मणः, एवम् अष्टविधा गतिः अस्य विसर्गस्य, उष्मणः विसर्गस्य भवति इति अस्य श्लोकस्य भावः। समीचीनम्। इदानीम् अग्रिमश्लोकेन ओकारस्य ऊष्मधर्मस्य विषये उच्यमानं वर्तते। श्लोकम् आदौ पठामः। यद्योभावप्रसन्धानम् उकारादिपरं पदं स्वरान्तं तादृशं विद्यात् अन्यद्व्यक्तमूष्मणः इति। यदि ओभावप्रसन्धानम् उकारादिपरं पदम्, अर्थात् नाम यः ओकारः लब्धः भवति अस्माकं सविधे विसर्ग सन्धिकार्यादिकं कृत्वा, तादृशः ओकारभावः, नाम तादृश ओकारभावेन युक्तं किञ्चन पदं, तस्मात् परतः उकारादिः किञ्चन पदम् अव्यवहितं यदि भवति, यद्योकारप्रसन्धानम् उकारादिपरं पदं, नाम परतः उकारादि किञ्चन पदं यदि भवति, तदा
पूर्वपदस्य अकारान्तः स्वरः ज्ञेयः। अपि च उकारादिः स्वरः यदि परतः न भवति तदा पूर्वपदस्य स्पष्टतया तत्र विसर्गस्य श्रवणं भवति। एवं खलु? विसर्गस्य न, परन्तु विसर्गस्य ओभावाख्यस्य रूपस्य तत्र गतिः अथवा स्थितिः अथवा उपस्थितिः अवगन्तव्या भवति। तदेव विसर्गविषयकः एव विषयः अत्र उच्यमानः वर्तते। नाम ओकारात् परतः एते वर्णाः भवन्ति तदा तस्य परिवर्तनं लोपः नाम अवादेशादिकं भवति, ततः लोपः भवति, यथा शाकल्यादि लोपव्यवस्था अस्माभिः दृष्टा, तादृशः विषयः अत्र उच्यमानः वर्तते। स्वरान्तं तादृशं विद्यात्, यदि उकारादिपरं परतः भवति, कस्मात् ओकारान्तात् पदात्, सम्यक् विद्यात् अन्यद्व्यक्तम् ऊष्मणः। अथ यदि तथा तादृशः उकारादिपदं परतः तादृशं न भवति तदा ओभावरूपः सः विसर्गः तत्र तथैव भवति, तथैव तिष्ठति इति भावः। सम्यक् तादृशानि इमानि उदाहरणानि अस्माभिः तत्र पूर्वं विचारितानि दृष्टानि एव सन्ति। इदानीम् अग्रिमश्लोकद्वारा हकारस्य उच्चारणविषये केचन विशेषाः उच्यमानाः सन्ति। तान् विशेषान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठे अस्माभिः 15 श्लोकाः अस्याः पाणिनीयशिक्षायाः पठिताः। एतेन प्रथमः पाठः पाणिनीयशिक्षा इत्याख्यस्य ग्रन्थस्य अस्माकं क्रमे सम्पन्नः अभूत्। अग्रिमे पाठे वयं पुनः अग्रिमं श्लोकमादाय उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टुय्यमानोऽप्यगुणो विभुर्विजयते तराम्।